इति श्री स्वस्ति भाषणं हरि ओम स्वस्ति न इंद्रो बृहस्पतिः स्वस्ति न पूर्वा विश्ववेदाः स्वस्ति नस्तारिष्टो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु गृहस्पतिः मारुतः कृष्णमातरः शोभं यावानो वेदतेषु जगमया अग्रेयवां मानवः सूरजगजातो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः सेनो यामदेवा भद्रं पश्येमाक्षभिर्यजनराः स्थिरैरङ्गैर्सुष्ठुवागुं सस्तनो विरसेमायिते महितं यदायो शरवेन्दु शरदो अन्तिदेवा यदराजगराजरसं तनूनां मामुदरासो यत्रपितरो भवन्ति मानो मर्यादि कथा जगन्यो आदित्यो आदितिरन्तरिक्षमदिते माता सपिता समुद्रः विश्वे देवा आदितिः पञ्चगणा आदितिर्जातमदितिर्जातवामद्योः शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरोधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सावा शान्तिरेति यतो यतः सविहसे ततो नो अभयङ्कर शान्नः गुरुभ्यजाभ्यो भयान्नः पशुभ्यः विश्वानि देव सवितर्तो हितानि पराशुभा यद्भद्रं तन्नया शुभः। ओम शांति शांति शांति।